अभिवादये अहमस्मि यशी भारद्वाजः अत्र भवतां भवतीनां च स्वागतं दूरदर्शन वार्ता प्रसारणे अस्मिन् अथ वार्ताः कृतज्ञं राष्ट्रं प्राक्तन राष्ट्रपते भारतरत्न मंडिताय डॉक्टर एपीजे अब्दुल कलामाय साश्रु अंत्य सौप्रस्थानिकं समर्पितवत् तद्गृहनगरे रामेश्वरं पदे ससैन्य सम्मानं तस्य अंत्य संस्कारो अनुष्ठितः यत्र प्रधानमन्त्रिणा नरेन्द्र मोदिना साकं नैके गणमान्य जनाः उपस्थिताः अभूवन् अस्मिन्नेव क्रमे श्रीमोदी कलामवर्यस्य परिवारजनान् अपि अमिलित् गूगलाख्येन अन्तर्जालीय अन्वेषणोपकरणेन अपि दिवं याताय कलामवर्याय श्रद्धाञ्जलि भरोर्पितः श्रद्धाञ्जलिरूपेण अमुना स्वमुखपटले कृष्णपटः प्रदर्शितः प्रस्तूयन्ते तावत् द्रुतवार्ताः सदन प्रविधिं सुचारुतया प्रवर्तयितुं आयोजिते सर्वदलीयोपवेशने लोकसभाध्यक्ष सुमित्रा महाजनः अचकथत् यत् समैः दलैः समेत्य संसदः सम्यक् प्रवर्तनोपायाः अन्वेषणीयाः भाजपा ब्रूते यत् संसदि प्रवर्तमानो गतिरोधः कांग्रेस राजनीतेरंश एव वित्तमन्त्री अरुण जेटली न्यगादीत् यत् राजनैतिकदलैः देशहिते समेत्य तत्परैर्भाव्यम् त्रिनवत्युत्तरैकोनशततमाब्दस्य मुम्बय्याक्रमणदोषी याकूब मेमनो नागपुरस्य केन्द्रीय कारागृहे कण्ठपाशदण्डेन दण्डितः यत्कृते परह्यः रात्रौ न्यायालयेन निर्णीतम् पाकिस्तान सैन्यबलैः जम्मूकश्मीरस्य पुंछ जनपदे पुनः संघर्षविरामोल्लङ्घनम् अकारि यत्र एको भटः वीरगतिमुपगतः दिल्ल्युच्चन्यायालयेन कांग्रेस सांसदयोः अंबिका सोनी कुमारी शैलजयोः राजकीयावास निरसन विषयाः अभ्यर्थनाः निरस्तीकृताः अमुना प्रतिसांसदं पञ्चविंशतिसहस्र राशिमितोर्थदण्डोऽपि घोषितः दिल्ली विश्वविद्यालये अवैधाभिलेखमुखेन प्रवेशविधाय वृन्दस्य अपराधिचतुष्टयं दिल्ल्यारक्षिबलैः निगृहीतम् एतद्विषयं प्राथमिकी सूचना प्रतिवेदनमपि पञ्जीकारितम् छत्तीसगढ़े दंतेवाड़ायां नक्सल संग्रामे आरक्षिबलैः एको हतः महिला नक्सलयुगं च निगृहीतं घटनास्थलात् बृहन्मात्रायां शस्त्राण्यपि प्राप्तानि बंगालखाते कोमेनाख्यं चक्रवातं प्रवर्तते भारतीयर्थविज्ञान विभागेन एतत्कारणात् अतिवृष्टिः तीव्रवायवश्च अनुमीयन्ते गुजराते जलौघप्रभावित क्षेत्रेषु साहाय्योद्धार कार्याणि सजवं प्रवर्तन्ते राष्ट्रियापत् प्रतिकारबलस्य चतुर्दश दलानि सैन्योदग्रयानसह कृतानि साहाय्यरतानि गुजरात प्रशासनेनापि 300 कोटिरूप्यकाणां राशि साहाय्यम् उद्घोषितम् नेपालेति वृष्टेरनन्तरं भूस्खलने प्रायेण 25 जनाः मृताः नैके च विलुप्ताः तत्र प्राविट्कालेऽस्मिन् भूस्खलनसङ्कटं वर्धत एव गृहमन्त्रिणा राजनाथसिंहेन गुरुदासपुरे विहितातङ्काक्रमणविषये ह्यो राज्यसभायां स्वीये वक्तव्ये निगदितं यत् प्रशासनं भारतस्य सुरक्षया समं क्रीडतो जनान् प्रत्युत्तरितुं प्रतिबद्धमस्ति तेनोक्तं यत् प्रशासनं पारेसीम्नः आतङ्कवादिनां कार्यजातं निरोद्धुं सर्वसम्भवोपायान् विधास्यति केन्द्रीय गृहमन्त्री राजनाथसिंह अचकथत् यत् याकूब विषये निष्पक्ष व्यवहारो विहितः असौ अवादीत् यत् याकूबाय स्वपक्षं प्रस्तोतुं पर्याप्तोऽवसरः प्रादीयत विषयेऽस्मिन् केन्द्रीय विधिमन्त्री सदानन्द गौड़ः अपि अभाणीत् यत् याकूब विषये सकलोऽपि विधिः सम्यक् परिपालितः आन्ध्रप्रदेशस्य सिकन्दराबादे रेलारक्षिभटैः तस्करैः अपहृताः 90+ बालाः संरक्षिताः सूत्रैः संसूचितं यत् एते बालाः उत्तरप्रदेशात् निगृहीताः अभूवन् एषु बालकेषु 20 बालाः अवयस्काः वर्ण्यन्ते वार्ता संस्करणम् एतत् सम्पद्यते अधुना अभिनववार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मङ्गलम्